शतमानं भवति भवति शतमानगं शतमानं भवति शतायुः शतायुर्भवति शतमानगं शतमानं भवति शतायुः शतमानमिति शतमानं भवति शतायुः शतायुर्भवति भवति शतायुः पुरुषः पुरुषः शतायुर्भवति भवति शतायुः पुरुषः शतायुः पुरुषः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः शतायुः शतायुः पुरुषः शतेन्द्रियः शतायुरिति शतायुः पुरुषः शतेन्द्रियः शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रिय आयुष्यायुष शतेन्द्रियः पुरुषः पुरुषः शतेन्द्रिय आयुषे शतेन्द्रिय आयुष्यायुष शतेन्द्रिय